श्रीगणेशाय नमः। अथ श्री नारायणहृदयस्तोत्र विनियोगः। अस्य श्री नारायण हृदयस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, नारायणो देवता, नारायणप्रीत्यर्थे पाठे विनियोगः। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः, नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः, नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः, नारायणपरो धर्मो नारायण नमोऽस्तु ते। नारायणः परो देवो विद्या नारायणः परः, विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाद्भवः, जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा, वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः, नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं, हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टिरूपाय नारायण नमोऽस्तु ते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुद्धर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकसायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो। मनस्थो भावनात्मकः। तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः। दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता। आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक्। त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेदद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परम्। लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्धोमादिकं कुर्यात् देतत् सङ्कलितं शुभम्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुधे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुधे। यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुधे। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। श्रीनारायणाष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते। नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते। नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते। नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रियाय। नारायणाय विरजाय नमो नमस्ते। नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवर्जितनिर्मलाय नारायणाय वरदाय नमो नमस्ते। नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते। नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते। वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभनाय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते। नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते। नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते। नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते। नारायणाय विदुराय च माधवाय नारायणाय कमठाय महीधराय नारायणाय उरगाधिपपञ्चकाय नारायणाय विरजा पतये नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते। नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रतोट्टनाय नारायणाय निजवानरजीवनाय नारायणाय सुभजाय नमो नमस्ते। नारायणाय सुरथाय सुहृच्छ्रिताय नारायणाय कुशलाय धुरन्धराय। धराय नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते। नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते। नारायणाय मणिश्वासनसंस्थिताय नारायणाय सतवीर्यसताननाय नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते। श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकविष्णिशात्वतां प्रसीदतां मे भगवान् सतां पतिः। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुर्लककुलावृतान्ननाब्जं विजयसखेरतिरस्तु मे नवध्या। अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ते तेनैकजन्मकृतपापचयाद् विमुक्ता नारायणे व्यवहितां गतिमाप्नुवन्ते। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः नारायण परो धर्मो नारायण नमोऽस्तु ते। नारायणः परो देवो विद्या नारायणः परः विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाद्भवः जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टिरूपाय नारायण नमोऽस्तु ते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुत्तर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्ममहाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकशायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चैतद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा। एतत्सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परम्। लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्धोमादिकं कुर्यात् देतत्सङ्कलितं शुभम्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुदे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुदे। यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं। गोपयेत् साधयेत् सुदे। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। श्रीनारायणाष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते। नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते। नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते। नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रयाय नारायणाय विरजाय नमो नमस्ते। नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवर्जितनिर्मलाय नारायणाय वरदाय नमो नमस्ते। नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते। नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते। वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभनाय नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते। नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते। नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते। नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय। नारायणाय मणिकौस्तुभभूषणाय। नारायणाय परमाय नमो नमस्ते। नारायणाय विदुराय च माधवाय। नारायणाय कमठाय महीधराय। नारायणाय उरगाधिपवञ्चकाय। नारायणाय विरजा पतये नमः। नारायणाय रविकोटिसमाम्बराय। नारायणाय च हराय मनोहराय। नारायणाय निजधर्मप्रतिष्ठिताय। नारायणाय च मखाय नमो नमस्ते। नारायणाय भवरोगरसायनाय। नारायणाय शिवचापप्रतोट्टनाय। नारायणाय निजवानरजीवनाय। नारायणाय सुभजाय नमो नमस्ते। नारायणाय सुरथाय सुहृच्छ्रिताय। नारायणाय कुशलाय धुरन्धराय। नारायणाय गजपाशविमोक्षणाय। नारायणाय जनकाय नमो नमस्ते। नारायणाय निजभृत्यप्रपोषकाय। नारायणाय शरणागतपञ्जराय। नारायणाय पुरुषाय पुरातनाय। नारायणाय सुपथाय नमो नमस्ते। नारायणाय मणिश्वासनसंस्थिताय। नारायणाय सतवीर्यसताननाय। नारायणाय पवनाय च केशवाय। नारायणाय रविभाय नमो नमस्ते। श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकविष्णिशात्वतां प्रसीदतां मे भगवान् सतां पतिः। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुर्लककुलावृतान्ननाब्जं विजयसखेरतिरस्तु मे नवध्या। अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ते। तेनैकजन्मकृतपापचयाद्विमुक्ता नारायणे व्यवहितां गतिमाप्नुवन्ते। उद्यदादित्यसङ्काशं पीतवासं चतुर्भुजं शङ्खचक्रगदापाणिं ध्याये लक्ष्मीपतिं हरिम्। ॐ नारायणः परं ज्योतिरात्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। नारायणः परो देवो धाता नारायणः परः नारायणः परो धाता नारायण नमोऽस्तु ते। नारायणः परं धाम ध्यानं नारायणः परः। नारायणपरो धर्मो नारायण नमोऽस्तु ते। नारायणः परो देवो विद्या नारायणः परः। विश्वं नारायणः साक्षान् नारायण नमोऽस्तु ते। नारायणाद् विधिर्जातो जातो नारायणाद्भवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। रविर्नारायणस्तेजः चन्द्रो नारायणो महा। वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। नारायण उपास्यः स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं। हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। निगमा वेदितानन्त कल्याण गुणवारिधे नारायण नमस्तेस्तु नरकार्णवतारक। जन्म मृत्यु जरा व्याधि पारतन्त्र्यादिभिः सदा दोषैर्स्पृष्टिरूपाय नारायण नमोऽस्तु ते। वेदशास्त्रार्थ्यं विज्ञान साध्यभक्त्येकगोचर नारायण नमस्तेस्तु मामुत्तर भवार्णवात्। नित्यानन्दमहोदार परात्पर जगत्पते नारायण नमस्तेस्तु मोक्षसाम्राज्यदायिने। आब्रह्मस्तं पर्यन्तमखिलात्म महाश्रय सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेस्तु प्रलयोदकसायिने। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेस्तु त्वां विना नहि मे गतिः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेस्तु पुनस्तेस्तु नमो नमः। नारायण त्वमेवासि दहराख्ये हृदि स्थितः प्रेरिता प्रेयमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा कृत्वा भजामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः। भावार्थकृतभवातीतो भवसौख्यप्रदो मम त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितं। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेव तां पुरस्कृत्य मम कामान् समर्थय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वदा सर्वदा विभो। पापिनामहमेकाग्रो दयालूनां त्वमग्रणिः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव शिष्टश्चेत् न स्यात् तव दयालुता आमयो वा न शिष्टश्चेत् दोषधस्य वृथोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधिक् त्वदन्यः कोऽत्र पापेभ्यः त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। प्रार्थना दशकं चैव मूलाष्टकमतः परं यः पठेत् शृणुयात् नित्यं। तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदम्। लक्ष्मीहृदयकं स्तोत्रं यदि चेदद्विना कृतम् तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यते सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वाभीष्टफलप्रदम्। जपेत् सङ्कलितं कृत्वा सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयम् आदौ जप्त्वा ततः परम्। लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनः पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। तद्वद्धोमादिकं कुर्यात् देतत् सङ्कलितं शुभम्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं शुभम्। लक्ष्मीहृदयके स्तोत्रे सर्वमन्यत् प्रकाशितं सर्वान् कामान् वाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यात् न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्रोक्तं ब्रह्मादिभिः पुरा। लक्ष्मीहृदयप्रोक्तेन विधिना साधयेत् सुदे तस्मात् सर्वप्रयत्नेन साधयेत् गोपयेत् सुदे। यत्र तत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाच वेताल भयं नैव तु सर्वदा। भृगुवारे तथा रात्रौ पूजयेत् पुस्तकद्वयं सर्वदा सर्वदा स्तुत्यं गोपयेत् साधयेत् सुदे। गोपनात् साधनान् लोके धन्यो भवति तत्त्वतः। श्रीनारायणाष्टोत्तरशतनामस्तोत्रम्। श्रीगणेशाय नमः। नारायणाय सुरमण्डनमण्डनाय नारायणाय सकलस्थितिकारणाय नारायणाय भवभीतिनिवारणाय नारायणाय प्रभवाय नमो नमस्ते। नारायणाय शतचन्द्रनिभाननाय नारायणाय मणिकुण्डलधारणाय नारायणाय निजभक्तपरायणाय नारायणाय सुभगाय नमो नमस्ते। नारायणाय सुरलोकप्रपोषकाय नारायणाय खलदुष्टविनाशकाय नारायणाय दितिपुत्रविमर्दनाय नारायणाय सुलभाय नमो नमस्ते। नारायणाय रविमण्डलसंस्थिताय नारायणाय परमार्थप्रदर्शनाय नारायणाय अतुलाय अतीन्द्रयाय नारायणाय विरजाय नमो नमस्ते। नारायणाय रमणाय रमावराय नारायणाय रसिकाय रसोत्सुकाय नारायणाय रजोवर्जितनिर्मलाय नारायणाय वरदाय नमो नमस्ते। नारायणाय वरदाय मुरोत्तमाय नारायणाय अखिलान्तरसंस्थिताय नारायणाय भयशोकविवर्जिताय नारायणाय प्रबलाय नमो नमस्ते। नारायणाय निगमाय निरञ्जनाय नारायणाय च हराय नरोत्तमाय। नारायणाय कटिसूत्रविभूषणाय नारायणाय हरये महते नमस्ते। वारायणाय कटकाङ्गदभूषणाय नारायणाय मणिकौस्तुभशोभनाय। नारायणाय तुलमौक्तिकभूषणाय नारायणाय च यमाय नमो नमस्ते। नारायणाय रविकोटिप्रतापनाय नारायणाय शशिकोटिसुशीतलाय। नारायणाय यमकोटिदुरासदाय नारायणाय करुणाय नमो नमस्ते। नारायणाय मुकुटोज्ज्वलसोज्ज्वलाय नारायणाय मणिनूपुरभूषणाय। नारायणाय ज्वलिताग्निशिखप्रभाय नारायणाय हरये गुरवे नमस्ते। नारायणाय दशकण्ठविमर्दनाय नारायणाय विनतात्मजवाहनाय। नारायणाय मणिकौस्तुभभूषणाय नारायणाय परमाय नमो नमस्ते। नारायणाय विदुराय च माधवाय नारायणाय कमठाय महीधराय। नारायणाय उरगाधिपपञ्चकाय नारायणाय विरजा पतये नारायणाय रविकोटिसमाम्बराय नारायणाय च हराय मनोहराय। नारायणाय निजधर्मप्रतिष्ठिताय नारायणाय च मखाय नमो नमस्ते। नारायणाय भवरोगरसायनाय नारायणाय शिवचापप्रतोट्टनाय। नारायणाय निजवानरजीवनाय नारायणाय सुभजाय नमो नमस्ते। नारायणाय सुरथाय सुहृच्छ्रिताय नारायणाय कुशलाय धुरन्धराय। नारायणाय गजपाशविमोक्षणाय नारायणाय जनकाय नमो नमस्ते। नारायणाय निजभृत्यप्रपोषकाय नारायणाय शरणागतपञ्जराय। नारायणाय पुरुषाय पुरातनाय नारायणाय सुपथाय नमो नमस्ते। नारायणाय मणिश्वासनसंस्थिताय नारायणाय सतवीर्यसताननाय। नारायणाय पवनाय च केशवाय नारायणाय रविभाय नमो नमस्ते। श्रियः पतिर्यज्ञपतिः प्रजापतिर्धियां पतिर्लोकपतिर्धरापतिः पतिर्गतिश्चान्धकविष्णिशात्वतां प्रसीदतां मे भगवान् सतां पतिः। त्रिभुवनकमलं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुर्लककुलावृतान्ननाब्जं विजयसखेरतिरस्तु मे नवध्या। अष्टोत्तराधिकशतानि सुकोमलानि नामानि ये सुकृतिनः सततं स्मरन्ते तेनैकजन्मकृतपापचयाद् विमुक्ता नारायणे व्यवहितां गतिमाप्नुवन्ते।